स्वसमेतु ते विश्वतः सोमवृष्णीयं भवावाजिस्य संगधे विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वरस्वामी देवताभ्यो नमः इति क्षीरेण स्नपयामि धतिक्रावण्णो कारिशं जिष्णोरस्वस्य वाजिनः सुरभिणमुखाकरत्प्रण आयुगं शीतारिषत् इति दध्ना स्नपयामि ओम शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्मना त्वच्छिद्रेण पवित्रेण वसो सूर्यसरश्मिभिः इति आज्येन स्नपयामि ओम मधुवातारदायते मधुक्षदन्ति सिन्धवः माध्वीर्नः सन्तोषधिः मधुनक्तमतोषसि मधुमत्पार्थिवगमृजः मधुदौर्यस्नः पिता मधुमानो वनस्पतिर्मधुमाकुं सूर्या माध्वीर्घावो भवन्तु नः इति मधुना स्नपयामि ओम स्वाधुः पवस्य दिव्याय जन्मने स्वाधुरिन्द्राय स्वहवीतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतिये मधुमामधाभ्य इति सर्करेण स्नपयामि या फलनीर्या फला पुष्पायास्य पुष्पणीः बृहस्पतिप्रसूतास्तानो मुञ्चन् गोमसः इति फलोदकेन स्नपयामि ओम हिरण्यवर्णाः शुचिः पावकायासु जातः कश्यपो यास्विन्द्रः अग्निम्या गर्भं दधिरेजरूपास्तान आपश्यग्विश्वना भवन्तु यसागुं राजा वरुणो याति मध्ये सत्यानुते औपश्यं जनानां मदं सुशियो या पावकास्तान आपश्यग्विश्वना भवन्तु यसां देवादिगृणं पक्षं या अन्तरिक्षे बहुधा भवन्ति या पृथ्वीं पैसोन्दन्ति शुक्रास्तान आपश्यग्विश्वना भवन्तु शिवे नमः चक्षुषा पश्यतापशिवाय तनवोपस्पृशत्वचं मे सर्वागुम् अग्निगुं रश्मिषदो उवे मयि वर्चो बलमोजो निदत्ता आपोहिष्टामयो भवस्तानूर्जे दधातनामहेरणाय चक्षसे यो वशिवतमो रसस्तस्य भाजीयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मथा आपो जनयथाचनः श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वरस्वामी देवताभ्यो नमः इति शुद्धोदकस्नानं ओम नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो अरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्तीर्त्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाभ्याय च नमः सष्प्याय च फेन्याय च नमः सिकाट्याय च प्रवाह्याय च प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमो सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ओम सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपात्स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दिशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽस्यायागुश्च पुरुषः पादोऽसि विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्बोधैः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामतो शासनानसने अपि तस्मात् शरण्यपात्रं मदोः पूर्णं ददाति मदव्योदानीति एकदा ब्रह्मणोपहाति एकदेवी यजमानादिश्चैतवददाति सम्भ्राजन्ति विराजन्तपुष्यैर्विराजनो गृहे लक्ष्मीराष्ट्रस्यां यतया मातरं विधामति सम्प्रदर्शयस्तु मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु नामया शिवाचण्डिका पञ्चायत देवता सहित कार्तिक मासोत्सवाङ्गत्वेन मंडप आवाहित सर्वाभ्यो देवताभ्यो सहित गणपति सुब्रह्मण्य धर्मशास्त्रा सहित श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वरस्वामी देवताभ्यो नमः कर्पूरानंद नीराजनं दर्शयामि आनंद नीराजनानंद शुद्धाचमनीयं समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव हर शंभो शंकर श्रीमद् रमारमण गोविंदो हरि।